इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्य वार्ताः। असमराज्ये अद्य हिमन्त बिस्व शर्मा नूतन मुख्यमन्त्रित्वेन शपथवचनं स्वीकरिष्यति। प्रधानमन्त्री नरेन्द्रमोदी पंजाब कर्नाटक बिहारोत्तराखण्ड राज्याणां मुख्यमन्त्रिभिः सह कोविड स्थितेः समीक्षाम् अकरोत्। समेधमानं कोविड संक्रमणम् अभिलक्ष्य राजधान्यां नवदिल्ल्यां उत्तरप्रदेशे कर्णाटके मिजोरमे च पिधानावधिः अग्रेसारितः। प्रशासनम् अद्यारभ्य नवदिल्ल्याम् अन्येष् सप्त केन्द्रेष् कोविड संक्रमितेभ्यः आयुश्चतुष्षष्टि औषधं वितरिष्यति। अपि च कोविड संक्रमणस्य द्वितीय लहरीम् अन्तरा भारतेन वैश्विकं साहाय्यं प्राप्यते। प्रियश्रोतारः, समस्तेऽपि देशे पुनः प्रवर्धमानेन विकरालेन कोरोना संक्रमणेन जनाः नितरां भयाकुलाः दृश्यन्ते। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधं स्वीकुर्वन्तु, असावधानतां नैव आचरन्तु, सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखावरणं सन्धारयन्तु, सामाजिकदूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधम् अपि सावधानता अपि। अधुना वार्ताः विशदीकृत्य। भाजपादलस्य वरिष्ठो नेता हिमन्त बिस्व शर्मा अद्य असमराज्यस्य नूतन मुख्यमन्त्रित्वेन पदगोपनीयतायाः शपथवचनं स्वीकरिष्यति। कोविड संक्रमणं निध्याय प्राशासनिक मानकानुगुणं शपथग्रहण समारोहायोजनं भविष्यति। अस्मिन् शपथग्रहण समारोहे पूर्वोत्तर क्षेत्रस्य कतिपय मुख्यमन्त्रिणः, राष्ट्रिय जनतांत्रिक संयुत्याः वरिष्ठ नेतारश्च उपस्थास्यन्ति। इतः प्राक् गतदिने श्री शर्मा सर्वसम्मत्या विधायक दलस्य नेता प्रचितः। राज्यस्य निवर्तमान मुख्यमन्त्रिणा सर्वानन्द सोनोवालेन मुख्यमन्त्रिपदाय हिमन्त बिस्व शर्मा इत्यस्य नाम प्रस्तावितः। प्रधानमन्त्रिणा नरेन्द्रमोदिना विगतेह्नि पंजाब कर्णाटक बिहारोत्तराखण्ड चेति राज्यचतुष्टयस्य मुख्यमन्त्रिभिः सह संवादं विधाय कोविड स्थितिः समीक्षिता। विगतेषु दिनेषु प्रधानमन्त्रिणा अन्यराज्याणां मुख्यमन्त्रिभिः साकम् अपि विषयेऽस्मिन् चर्चा कृता। स्वास्थ्य सम्बद्ध सौविध्यं सूच्यौषधाभियानस्य च स्थितिः परिज्ञाता। प्रधानमन्त्री इतः प्राक् तमिलनाडोः, झारखण्डस्य, ओडिशायाः, तेलंगानायाः, महाराष्ट्रस्य, मध्यप्रदेशस्य, सिक्किमस्य च मुख्यमन्त्रिभिः सह संवादं कृतवान्। देशे समेधमानं कोविड संक्रमणं निध्याय नैकेषु राज्येषु पिधानावधिः समेधितः। अद्यारभ्य राजधान्यां नवदिल्ल्यां प्रतिबन्धितेषु इतोऽपि काठोर्यं प्रवर्तयिष्यते। सामाजिकायोजनानि, मेट्रो रेल संचालनं च पूर्णतया प्रतिबन्धितानि। देहलीम् अतिरिच्य उत्तरप्रदेशे, कर्णाटके, मिजोरमे, उत्तराखण्डे, केन्द्रशासिते जम्मूकश्मीरे च पिधानावधिः समेधितः। प्रशासनेन उक्तं यत् सामान्यरूपेण कोविड संक्रमितेभ्यः आयुश्चतुष्षष्टि औषधं प्रदातुम् अद्यारभ्य नवदिल्ल्याम् इतोऽपि सप्त केन्द्राणि प्रारप्स्यन्ते। आयुषमन्त्रालयेनोक्तं यत् निजगृहेषु अथ च प्राशासनिक संस्थानेषु उपचर्यमाणेभ्यः नूतनकेन्द्रेभ्यः लाभावाप्तिः भविष्यति। संक्रमितजनस्य कोविड परीक्षणस्य पत्रम्, आधारपत्रं च प्रस्तूय निःशुल्कौषधिः प्राप्स्यते। भारते कोविड संक्रमणस्य द्वितीयलहरीं प्रवर्धतेतराम्। संक्रमणस्य प्रभावम् अन्तरा भारतेन वैश्विकं साहाय्यं प्राप्स्यते। केन्द्रेण च वैश्विक साहाय्यं राज्येषु प्रापयितुं प्रभावपूर्णा व्यवस्था निर्मीयते। केन्द्रीय स्वास्थ्य मन्त्रालयेनोक्तं यत् इदानीं यावत् अष्टत्रिंशदुत्तर अष्टशतं प्राणवायु शटिकाः राज्येषु प्रेषितानि। इति वार्ताः।